अथ यन्त्रोद्धारकः हनुमत्स्तोत्रम्। नमाम्यदूतं रामस्य सुखदं च सुरद्रुमं हीनवृत्तिमहाभावं सर्वशत्रुनिवारणं नानारत्नसमायुक्तकुण्डलादिविराजितं सर्वदाभीष्टदातारं सदा वैरुणमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थो गिरौ सदा तुङ्गभोगितरन्तस्य वातेन परिशोभिते नानादेशगते सद्बुत्सेव्यमानं नृपोत्तमे धूपं दीपं नैवेद्यं च पञ्चखाद्ये च भक्तिता भजामि हनुमन्तं दैवकान्तां समप्रभुं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरं खलु पुत्रार्ति लभते पुत्रं यशोर्ति लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वकामासु संदेहो हरिः साक्षी जगत्पतिः यत्करो यत्र संदेहः स याकी नरकरूपम्। श्री व्यासतीर्थ विरचित यन्त्रोद्धारक हनुमत्स्तोत्रम्।